ॐ विदिताखिलशास्त्रसुधा जलधे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्करदेशिकमे शरणम्। करुणावरुणालय पालय मां भवसागरदुःखविदूनहृदम्। रचयाखिलदर्शनतत्त्वविदं भवशङ्करदेशिकमे शरणम्। भवता जनता सुखिता भविता निजबोधविचारण चारुमते। कलयेश्वर जीव विवेकविदं भवशङ्करदेशिकमे शरणम्। भवयेव भवानिति मे नितरां समजायत चेतसि कौतुकिता। मम वारय मोहमहाजलधिं भवशङ्करदेशिकमे शरणम्। सुकृते बहुधा भवतो भविता समदर्शनलालसता। अतिदीनमिमं परिपालय मां भवशङ्करदेशिकमे शरणम्। जगतीमवितुं कलिताकृतयो विचरन्ति महामहसश्चलतः। अहिमांशुरिवात्र विभासि गुरो भवशङ्करदेशिकमे शरणम्। गुरुपुङ्गवपुङ्गवकेतनते समतामयतां न हि कोऽपि सुधीः। शरणागतवत्सल तत्त्वनिधे भवशङ्करदेशिकमे शरणम्। विदिता न मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो। धृतमेव विधेहि कृपां सहजां भवशङ्करदेशिकमे शरणम्। भवशङ्करदेशिकमे शरणम्।